अथ कीलकम् ओम मस्य श्री कीलक मंत्रस्य शिवऋषिः अनुष्टुप छंदः श्री महासरस्वती देवता श्री जगदम्बापी तीर्थं सप्तसती पाठांकं जपे विनियोगः ओम नमश्चंडिकाय मार्कण्डेय उवाच ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्री प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामपि कीलकम् सोऽपि क्षेमो वाप्नोति सततम् जाप्य तत्परः सिद्ध्यन्तु चाटनादीनि वस्तूनि सकलानपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधम् तन्त्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत् सर्वमुच्चाटनादिकम् समग्राणि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रियामास सर्वमेवमिदं शुभं स्तोत्रं वैचण्डिकायास्तु तच्च गुप्तं चकारशः समाप्तिं च पूर्णस्य तां यथा वनयन्त्रणां सोऽपि क्षेमो वाप्नोति सर्वमेवं न संशयः कृष्णाय वा चतुर्दश्याम् अष्टम्यां वा समाहित तदाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलतम् योनिष्कीलां विदायीनां नित्यं जप्ति संस्फुटं स सिद्ध स गणसोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापि हजायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनशयति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधेह सौभाग्यादि च यत्किञ्चिद् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमाने अस्मिन् स्तोत्रे सम्पत्तिरुच्यके है भवत्येव समग्रापि ततः प्रारभ्यमेव तत ऐश्वर्यं यत्प्रसादेन सौभाग्य आरोग्य सम्पदः शत्रुहानिः परो मोक्षः स्तूयते सान किं जनेह ओम इति देव्या कीलक स्तोत्रं सम्पूर्णम्।